अद्य वयं संस्कृतस्य 100 महत्वपूर्णान् प्रश्नान् पश्यामः। तर्हि वयम् आरभामहे। प्रश्नः: शरीरस्य उपरि भागः किम्? उत्तरः शिरः। प्रश्नः: दर्शनस्य अङ्गं किम्? उत्तरः नेत्रम्। प्रश्नः: श्रवणस्य अङ्गं किम्? उत्तरः कर्णः। प्रश्नः: घ्राणस्य अङ्गं किम्? उत्तरः नासिका। प्रश्नः: रसनायाः अङ्गं किम्? उत्तरः जिह्वा। प्रश्नः: चिन्तनस्य मुख्यम् अङ्गं किम्? उत्तरः मस्तिष्कम्। प्रश्नः: रक्तं पंपयति कः अङ्गः? उत्तरः हृदयम्। प्रश्नः: श्वसनस्य अङ्गं किम्? उत्तरः फुफ्फुसम्। प्रश्नः: भोजनं पचति कः अङ्गः? उत्तरः आमाशयः। प्रश्नः: गमनस्य अङ्गं किम्? उत्तरः पादः। प्रश्नः: ग्रहणकार्यस्य अङ्गं किम्? उत्तरः हस्तः। प्रश्नः: शरीरम् आच्छादयति किम्? उत्तरः त्वचा। भोजनं चार्वयति कः अङ्गः? उत्तरः दन्तः। शरीरस्य आधारः किम्? उत्तरः मेरुदण्डः। प्रश्नः: मूत्रं निर्माति कः अङ्गः? उत्तरः वृक्कः। प्रश्नः: रक्तं शुद्धयति कः अङ्गः? उत्तरः यकृत्। प्रश्नः: सन्तुलनं रक्षयति कः अङ्गः? उत्तरः कर्णः। प्रश्नः: भोजनः निगलति का नलिका? उत्तरः अन्ननलिका। शरीरस्य रक्षणं किं करोति? उत्तरः त्वचा। प्रश्नः: शरीरस्य बलं वर्धयति कः अङ्गः? उत्तरः मांसपेशी। प्रश्नः: दृष्टे पलनं किम्? उत्तरः पलकम्। प्रश्नः: अश्रुम् उत्पादयति कः अङ्गः? उत्तरः अश्रुग्रन्थिः। प्रश्नः: वदनस्य अग्रभागः किम्? उत्तरः मुखम्। प्रश्नः: वाणीम् उत्पादयति कः अङ्गः? उत्तरः कण्ठः। प्रश्नः: श्वासं नासायाः अन्तर्गमति किम्? उत्तरः नासापुटम्। प्रश्नः: रक्तस्य वाहिन्यः कः? उत्तरः शिरा। प्रश्नः: रक्तस्य वहनं का कुर्वन्ति? उत्तरः धमनीः। प्रश्नः: अन्नस्य शोषणं कः अङ्गः करोति? उत्तरः क्षुद्रान्त्रम्। प्रश्नः: जलस्य शोषणं कः अङ्गं करोति? जलस्य शोषणं कः अङ्गः करोति? उत्तरः स्थूलान्तरम्। प्रश्नः: शरीरस्य भारं वहति किम्? उत्तरः अस्थिः। शरीरस्य स्नायवः किं कुर्वन्ति? उत्तरः गमनं साहाय्यं कुर्वन्ति। प्रश्नः: रक्तं सञ्चयति कः अङ्गः? उत्तरः प्लीहा। प्रश्नः: भोजनं मुखे स्थापयति किम्? उत्तरः ओष्ठः। नेत्रस्य वर्णभागः किम्? उत्तरः पुतली। प्रश्नः: कर्णस्य बाह्यभागः किम्? उत्तरः कर्णपल्लवः। प्रश्नः: श्वासनलिका किम्? उत्तरः श्वासनलिका। प्रश्नः: शरीरस्य तापमानं नियच्छति किम्? उत्तरः त्वचा। प्रश्नः: नखाः कुत्र भवन्ति? उत्तरः अङ्गुलिषु। प्रश्नः: केशाः कुत्र भवन्ति? उत्तरः शिरसि। प्रश्नः: जिह्वायाः कार्यं किम्? उत्तरः रसज्ञानम्। प्रश्नः: दृष्टिं साहाय्यं किम्? उत्तरः भ्रुकुटिः। प्रश्नः: हृदयस्य रक्षणं किं करोति? उत्तरः पशलाः। प्रश्नः: रक्तं वहति कः द्रवः? उत्तरः प्लाज्मा। प्रश्नः: शरीरस्य दृढता किं ददाति? उत्तरः अस्थिपञ्जरम्। प्रश्नः: पादस्य अङ्गुल्यः किम्? उत्तरः पादाङ्गुलयः।
प्रश्नः हस्तस्य अङ्गुलयः किम्? उत्तरः हस्ताङ्गुलयः। प्रश्नः जिह्वायाः मूलं किम्? उत्तरः कण्ठः। प्रश्नः मूत्रस्य संग्रहस्थानं किम्? उत्तरः मूत्राशयः। प्रश्नः रक्तकोशाः कुत्र निर्मीयन्ते? उत्तरः अस्थिमज्जायां। प्रश्नः वायुं शुद्धयति कः अङ्गः? उत्तरः नासिका। प्रश्नः मुखस्य आन्तरिकभागः किम्? उत्तरः तालुः। प्रश्नः कण्ठे स्थितः स्वरयन्त्रे किम्? उत्तरः स्वरयन्त्रम्। प्रश्नः शरीरस्य गन्धं ज्याति किम्? उत्तरः नासिका। शरीरस्य स्पर्श ज्याति किम्? उत्तरः त्वचा। प्रश्नः शरीरस्य श्रवणशक्तिः किम्? उत्तरः कर्णः। प्रश्नः शरीरस्य दृष्टिशक्तिं किम्? उत्तरः नेत्रम्। प्रश्नः शरीरस्य स्वादशक्तिः किम्? उत्तरः जिह्वा। प्रश्नः शरीरस्य गमनशक्तिः किम्? उत्तरः पादाः। प्रश्नः शरीरस्य कार्यशक्तिः किम्? उत्तरः हस्तः। प्रश्नः रक्तस्य मुख्यवाहकः कः? उत्तरः हृदयम्। प्रश्नः फुफ्फुसयोः संख्या कति? उत्तरः 2। प्रश्नः वृक्कयोः संख्या कति? उत्तरः 2। प्रश्नः नेत्रयोः संख्या कति? उत्तरः 2। प्रश्नः कणयोः संख्या कति? उत्तरः 2। प्रश्नः दन्तानां संख्या कति पूर्णावस्थायाम्? उत्तरः 32। प्रश्नः शरीरस्य ऊर्ध्वभागः किम्? उत्तरः शिरः। प्रश्नः शरीरस्य मध्यभागः किम्? उत्तरः उदरम्। प्रश्नः शरीरस्य अधोभागः किम्? उत्तरः पादः। प्रश्नः हृदयस्य स्थानं कुत्र? उत्तरः वाम वक्षसि। प्रश्नः यकृतस्य स्थानं कुत्र? उत्तरः दक्षिणोदरे। प्रश्नः आमाशयस्य स्थानं कुत्र? उत्तरः उदरे। प्रश्नः फुफ्फुसस्य स्थानं कुत्र? उत्तरः वक्षसि। प्रश्नः मूत्राशयस्य स्थानं कुत्र? उत्तरः अधोउदरे। प्रश्नः प्लीहायाः स्थानं कुत्र? उत्तरः वामोदरे। प्रश्नः शिरसि स्थितं मुख्यम् अङ्गं किम्? उत्तरः मस्तिष्कम्। प्रश्नः शरीरस्य सन्धवः किम्? उत्तरः जोडाः सन्धयः। प्रश्नः रक्तस्य रङ्गं किम्? उत्तरः लोहितः। प्रश्नः त्वचायाः बाह्यस्तरः किम्? उत्तरः एपिडर्मिस् बाह्यत्वचा। प्रश्नः अस्थीनां संयोजकः कः? उत्तरः स्नायुः। प्रश्नः शरीरस्य चालनं कः करोति? उत्तरः मांसपेशी। प्रश्नः नेत्रस्य रक्षणं किं करोति? उत्तरः पलकम्। प्रश्नः कर्णस्य आन्तरिकभागः किम्? उत्तरः अन्तःकरणः। प्रश्नः जिह्वायाः अग्रभागः किम्? उत्तरः अग्रजिह्वा। प्रश्नः नासायाः अग्रभागः किम्? उत्तरः नासापटुः। प्रश्नः मुखस्य द्वारं किम्? उत्तरः ओष्ठः। प्रश्नः दन्तानां मूलं किम्? उत्तरः मसूड़ा। प्रश्नः श्वासप्रश्वासस्य केन्द्रं किम्? श्वासप्रश्वासस्य केन्द्रं किम्? उत्तरः फुफ्फुसम्। शरीरस्य उष्णता कः नियच्छति? उत्तरः त्वचा। प्रश्नः रक्तस्य सञ्चारमार्गः कः? उत्तरः रक्तवाहिन्यः। प्रश्नः मस्तिष्कस्य आवरणं किम्? उत्तरः कपालम्। प्रश्नः शिरसि शोभां ददाति किम्?
उत्तरः केशाः। प्रश्नः पादस्य तलभागः किम्? उत्तरः पादतलम्। प्रश्नः हस्तस्य तलभागः किम्? हस्तस्य तलभागः किम्? उत्तरः करतलम्। प्रश्नः शरीरस्य ग्रीवा किम्? उत्तरः ग्रीवा गर्दनम्। प्रश्नः शरीरस्य वक्षः किम्? उत्तरः उदरः। उरः। प्रश्नः शरीरस्य पृष्ठभागः किम्? उत्तरः पृष्ठम्। प्रश्नः शरीरस्य कटिभागः किम्? उत्तरः कटिः। प्रश्नः रक्तस्य शुद्धीकरणं कः करोति? उत्तरः वृक्कः। प्रश्नः अन्नस्य मार्गः कः? उत्तरः अन्ननलिका। प्रश्नः शरीरस्य सम्पूर्णसंरचना किं कहलाति? उत्तरः मानवशरीरम्। इति समाप्तम्।